पाठः। यज्ञेन यज्ञं यज्ञं यज्ञेन यज्ञेन यज्ञं यज्ञम् अयजन्त अयजन्त यज्ञं यज्ञेन यज्ञेन यज्ञं यज्ञम् अयजन्त अयजन्त देवाः देवा अयजन्त यज्ञं यज्ञेन यज्ञेन यज्ञं यज्ञम् अयजन्त अयजन्त देवाः देवास्तानि तानि देवा अयजन्त यज्ञं यज्ञेन यज्ञेन यज्ञं यज्ञम् अयजन्त अयजन्त देवाः देवास्तानि तानि धर्माणि धर्माणि तानि देवा अयजन्त यज्ञं यज्ञेन यज्ञेन यज्ञं यज्ञम् अयजन्त अयजन्त देवाः देवास्तानि तानि धर्माणि धर्माणि प्रथमानि प्रथमानि धर्माणि तानि देवा अयजन्त यज्ञं यज्ञेन यज्ञेन यज्ञं यज्ञम् अयजन्त अयजन्त देवाः देवास्तानि तानि धर्माणि धर्माणि प्रथमानि प्रथमानि आसन् आसन् प्रथमानि धर्माणि तानि देवा अयजन्त यज्ञं यज्ञेन यज्ञेन यज्ञं यज्ञम् अयजन्त अयजन्त देवाः देवास्तानि तानि धर्माणि धर्माणि प्रथमानि प्रथमानि आसन् आसन्निति आसन् तेह हा है तेह हा नाकं नाकं हा तेह हा नाकं नाकं महिमानः महिमानः नाकं हा तेह हा नाकं नाकं महिमानः महिमानः सदन्त सदन्त महिमानः नाकं हा तेह हा नाकं नाकं महिमानः महिमानः सदन्त सदन्त यत्र यत्र सदन्त महिमानः नाकं हा तेह हा नाकं नाकं महिमानः महिमानः सदन्त सदन्त यत्र यत्र पूर्वे पूर्वे यत्र सदन्त महिमानः नाकं हा तेह हा नाकं नाकं महिमानः महिमानः सदन्त सदन्त यत्र यत्र पूर्वे पूर्वे साध्याः साध्या पूर्वे यत्र सदन्त महिमानः नाकं हा तेह हा नाकं नाकं महिमानः महिमानः सदन्त सदन्त यत्र यत्र पूर्वे पूर्वे साध्याः साध्या सन्ति सन्ति साध्या पूर्वे यत्र सदन्त महिमानः नाकं हा तेह हा नाकं नाकं महिमानः महिमानः सदन्त सदन्त यत्र यत्र पूर्वे पूर्वे साध्याः साध्या सन्ति सन्ति देवाः देवाः सन्ति साध्या पूर्वे यत्र सदन्त महिमानः नाकं हा तेह हा नाकं नाकं महिमानः महिमानः सदन्त सदन्त यत्र यत्र पूर्वे पूर्वे साध्याः साध्या सन्ति सन्ति देवाः देवा